शृण्वन्तु मित्राणि न इदं कार्यालयस्य कथा इदं तु आत्मनः कथा। चत्वारः पुरुषाः सर्वजनः कश्चित् किञ्चित् न कोऽपि एते चत्वारः वसन्ति कुत्र तव अन्तरे एव। एकं कार्यमासीत् महत्वपूर्णं तस्य कथा हास्यपूर्णा परन्तु अन्ते गम्भीरा। कार्यालये चत्वारि आसनानि चत्वारि दीपाः ज्वलन्ति। एकः प्रत्यालये धूलिमया पुस्तिका अत्यावश्यकं लिखितं तस्याम्। भृत्यः तां पुस्तिकां सर्वजनस्य पटले स्थापयति। अरे इदं तु अत्यावश्यकं, कश्चित् अवश्यं करिष्यति, सर्वे कुर्वन्ति, किमर्थं चिन्ता? सर्वजनस्य कार्ये सर्वजनाः उत्तरदायिनः। सा पुस्तिकां कश्चितस्य पटले प्रेरयति। पुनः मम उपरि? सर्वदा अहमेव किञ्चित् कुर्यात्, सः समर्थः, अहं तु क्लान्तः। सा पुस्तिकां किञ्चितस्य पटले घ्रिषति। शब्दः, कष्टः, काष्ठप्रकारः। अहं तु अवकाशे एव अद्य। मम कार्यं न एतत्, न कोऽपि करिष्यति, सः अवश्यं करिष्यति। सा पुस्तिकां चतुर्थे पटले स्थापयति। रिक्तं, धूलिमयम्, एकेन नामपत्रेण न कोऽपि। दीपः प्रवाते कम्पते, आसनं शून्यं, परन्तु पुस्तिका तत्रैव। देवाः साक्षिणः चत्वारः उपस्थिताः, कार्यं तत्रैव, परन्तु कर्तव्यं न कुर्वन्ति। गीता वदति न हि कश्चित् क्षणमपि जातु तिष्ठत्याकर्मकृत्, कोऽपि क्षणमपि अकर्मकः न तिष्ठति। यदा त्वं न करोमि इति वदसि तदापि कर्म कुर्वन् असि। अकर्मणः कर्मणा दिनानि गच्छन्ति। एकं द्वे त्रीणि। पुस्तिका धूल्या आवृता। कैबिनेट् उपरि ऊर्णनाभः जालं वितनोति। आगन्तुकः एकः वृद्धः कृशतनुः प्रतिदिनं पटले समागच्छति। हस्तयोः एका पोतली जीर्णवस्त्रेण बद्धा। सः निर्वेदेन प्रतीक्षते। प्रथमे दिने सर्वजनः लड्डुभक्षणं कुर्वन्। कश्चित् त्वं किमर्थं न कृतवान्? मम कार्यं नैव, किञ्चित् दोषी। मया न करणीयं, न कोऽपि वचनं दत्तवान्। रिक्तम् आसनं, दीपः कम्पते। द्वितीयं दिनं शब्दाः उच्चतराः। त्रयः पुरुषाः एककाले आक्रन्दन्ति। त्रिस्रियं दिनं पश्यत, सर्वजनः कश्चित् किञ्चित् सर्वे मिलित्वा गर्जन्ति। पत्राणि उड्डीयन्ते, फाइलाः पतन्ति, शोरगुलः महान्। पश्यत पश्यत, चत्वारः पुरुषाः, चत्वारि मुखानि, परन्तु एकः एव अहङ्कारः नृत्यति। अहं न करोमि, अहं न दायी, एषः अहङ्कारस्य चतुर्विधः नृत्यः। पश्यत पश्यत, चत्वारः पुरुषाः, चत्वारि मुखानि, परन्तु एकः एव अहङ्कारः नृत्यति। अहं न करोमि, अहं न दायी, एषः अहङ्कारस्य चतुर्विधः नृत्यः। आगन्तुकस्य पोतली पतति। तस्याः अन्तरात् एका चित्रपटिका। बालकः एकः मालया वेष्टितः मृतः। तस्य पुत्रः मृतः। आगन्तुकः न धनं याचते, न प्रमाणपत्रं याचते, केवलम् एकं हस्ताक्षरं मृत्योः प्रमाणपत्रे। एकं हस्ताक्षरं यत् अस्मिन् फाइले अद्यापि लम्बितम्। चत्वारः पुरुषाः मौनाः। तृतीये दिने कण्ठः शुष्कः, शरीरं क्लान्तम्। एकैकः जलपानार्थं कोणे स्थितं जलयन्त्रं प्रति गच्छति। परन्तु अद्य जलयन्त्रं न यन्त्रं, जलयन्त्रं सः एव ह्रदः, महाभारतस्य ह्रदः, यत्र यक्षः प्रतीक्षते। दीपाः मन्दं ज्वलन्ति, नीला प्रभा उदयते। सूत्रधरः जलयन्त्रस्य उपरि पद्मासने उपविष्टः।
तस्य नेत्रे ज्वलन्ति सूत्रधरः न अद्य यक्षः। तिष्ठता जलं पातुमिच्छसि पूर्वं मम प्रश्नस्य उत्तरं देहि। अनुत्तीर्णः मृतः इव पतिष्यसि, उत्तीर्णः स्वस्य आत्मानं प्राप्स्यसि। एषः एव सः यक्षस्य प्रश्नः। महाभारते वनपर्वणि यत्र 4 पाण्डवाः मृताः पतिताः एकः युधिष्ठिरः उत्तराणि दत्तवान् सर्वान् जीवित्वा अनयत्। अद्य 4 अहङ्काराः ह्रदस्य तटे यक्षः प्रतीक्षति। प्रथमः प्रश्नः। सर्वजना शृणु। किं स्विद् गुरुतरं भूमेः, किं स्विद् उच्चतरं नभसः, किं स्विद् वेगवत्तरं वायोः, किं स्विद् बहुतरं तृणात्। सर्वजनस्य उत्तरम्। सर्वे जानन्ति। कश्चित् वदतु। सः जलार्थं हस्तं प्रसारयति, पतति शीर्षं जलयन्त्रे। प्रथमः दीपः निर्वापितः। उत्तरम्। माता गुरुतरा भूमेः, पिता उच्चतरः नभसः, मनो वेगवत्तरं वायोः, चिन्ताः बहुतराः तृणात्। परन्तु त्वं मातरमपि सर्वजनाय अर्पयसि, पितरमपि कस्मैचित् अर्पयसि, मनः अपि अकर्मणि अर्पयसि। तव अहङ्कारः पृथिव्याः अपि गुरुतरः। द्वितीयः प्रश्नः। कश्चित्। शृणु। कः शत्रुर्दुर्जयः पुंसां, कः च व्याधिरनन्तकः, कीदृशश्च स्मृतः साधुः, असाधुः कीदृशः स्मृतः। शत्रुः। सर्वे मम शत्रवः। व्याधिः। सर्वे मम भारं ददाति। साधुः अहमेव, असाधुः किञ्चित्। सः अपि पतति। द्वितीयः दीपः निर्वापितः। उत्तरम्। क्रोधः शत्रुर्दुर्जयः, लोभो व्याधिरनन्तकः, सर्वभूतहितो साधुः, अनुरंशः असाधुः। त्वं स्वस्य क्रोधं सर्वजनस्य इति वदसि, स्वस्य लोभं किञ्चित् इति आरोपयसि। तव शत्रुः न कोऽपि अन्यः, त्वमेव। तृतीयः प्रश्नः। किञ्चित् शृणु। किं स्विद् एकपदं धर्म्यं, किं स्विद् एकपदं यशः, किं स्विद् एकपदं स्वर्ग्यं, किं स्विद् एकपदं सुखम्। एकं पदम्। अहं तु न जानामि। कश्चित् ज्ञास्यति। अहं भीतः। सः अपि सीदति। तृतीयः दीपः निर्वापितः। उत्तरं दाक्षम् एकपदं धर्म्यं, दानम् एकपदं यशः, सत्यम् एकपदं स्वर्ग्यं, शीलम् एकपदं सुखम्। एकमेव पदं कर्तव्यमासीत्, हस्ताक्षरस्य एकं पदं, तत् अपि न उद्धृतवान्। तव सामर्थ्यं तव भयस्य कारागारे बद्धम्। चतुर्थः प्रश्नः। न कोऽपि। त्वम् अनुपस्थितः। परन्तु मम प्रश्नः तुभ्यमेव। कः सुखी, कः च आश्चर्यं, कः कन्थाः, किं च वार्ता। अहन्यहनि भूतानि गच्छन्ति यममन्दिरम्, शेषाः स्थावरमिच्छन्ति, किम् आश्चर्यम् अतः परम्। उत्तराणि। धन्यः सुखी यः न ऋणी, यः न प्रवासी, यः गृहे एव सायं भोजनं करोति। आश्चर्यं मृत्युं प्रत्यहं पश्यन्नपि मनुष्यः स्थिरम् इच्छति। पन्थाः महाजनः येन गतः स पन्थाः। वार्ता कालः पचति भूतानि। त्वं न कोऽपि, परन्तु त्वमेव सत्यतमः, यतः सर्वे कदाचित् न कोऽपि भविष्यन्ति। मृत्योर्मन्दिरे। चतुर्थः दीपः निर्वापितः। परन्तु धूमः न उत्थितः, शान्तः एव निर्वृतः। 4 अहङ्काराः
हृदस्य तटे पतिताः। यक्षः एकं जलबिन्दुम् अङ्गुल्यां धारयति। युधिष्ठिरः एकमेव भ्रातरं पुनर्जीवितुं वरम् अयाचत, परन्तु धर्मदृष्ट्या न ज्येष्ठं न प्रियम्, अपितु यः मातुः पुत्रः सः। तस्य निःस्वार्थत्वेन सर्वे चत्वाराः उत्थिताः। अद्य त्वम् अपि तथैव। एकः उत्तिष्ठ, सर्वे उत्थास्यन्ति। यः स्वार्थं त्यजति सः चत्वारः अहङ्कारान् जयति। जलबिन्दुः पतति, चत्वाराः पुरुषाः चेतनां लभन्ते। एकैकः उत्थाय अन्यं पश्यति। सर्वे मिलित्वा एकं मुखम्, एकः आत्मा। गीता वदति यद्यदाचरति श्रेष्ठः तत्तदैवति राजनः। कर्मण्येवाधिकारस्थे मा फलेषु कदाचन। परन्तु अद्य अहं तुभ्यम् अन्यं सूत्रं वदामि। यः कार्यं पश्यति तस्य एव कार्यम्। यः न पश्यति सः अन्धः। यः पश्यति न च करोति सः मृतः जीवन्तः। सर्वजनः छायां त्यक्त्वा फैल् उद्धरति, पत्राणि वाचति, तस्य मुखं परिवर्तते। कश्चित् पटलं त्यक्त्वा आगन्तुकस्य समीपं गच्छति, तस्य चित्रपटिकां गृहीत्वा मृदुतया पोतलायां स्थापयति। किञ्चित् फले हि उद्घाटयन्ति, लेखनीम् उन्मज्जयति, हस्ताक्षरं करोति, दृढम्, तस्य हस्तः न कम्पते। चतुर्थम् आसनम् अद्य शून्यं न। एकं नामपत्रं नभम्, एकम् एव देवनागरी अक्षरम् अहम्। आगन्तुकः हस्ताक्षरितं पत्रं स्वीकरोति, उन्मीलितनेत्रैः सूत्रधाराय प्रणमति, स्वर्णप्रभायां निर्गच्छति। चत्वाराः दीपाः अद्य एकत्र उज्ज्वलतराः ज्वलन्ति। यः पश्यति कार्यं सः कर्ता, यः न करोति स एव हन्ता। न सर्वजनः न कश्चित् न किञ्चित् न च न कोऽपि। अहमेव कर्ता, अहमेव साक्षी। कस्य कार्यं? मम एव।